अथैकोनषष्टितमः सर्गः। तवाक्यम् तु राजानम् कृपया कुशिकात्मजः अब्रवीन्मधुरम् वाक्यम् साक्षाच्चण्डालताम् गतम्। इक्ष्वाको स्वागतम् वत्स जानामि त्वाम् सुधार्मिकम् शरणम् ते प्रदास्यामि मा भैषीर्नृपपुङ्गवा। अहमामन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः यज्ञसाह्यकरान् राजंस्ततो यक्ष्यसि निर्वृतः। गुरुशापकृतम् रूपम् यदिदम् त्वयि वर्तते अनेन सह रूपेण सशरीरो गमिष्यसि। हस्तप्राप्तमहम् मन्ये स्वर्गम् तव नराधिप यस्त्वम् कौशिकमागम्य शरण्यम् शरणागतः। एवमुक्त्वा महातेजाः पुत्रान् परमधार्मिकान् व्याधिदेशमहाप्राज्ञान् यज्ञसंभारकारणात् सर्वान् शिष्यान् समाहूय वाक्यमेतदुवाचः। सर्वान् ऋषीन् समासिष्ठानानयध्वम् ममाज्ञया स शिष्यान् सुहृदश्चैव सर्त्विजः सुबहुश्रुतान्। यदन्यो वचनम् ब्रूयान् मद्वाक्यबलचोदितः तत्सर्वमखिलेनोक्तम् ममाख्येयमनादृतम्। तस्य तद्वचनम् श्रुत्वा दिशो जग्मुस्तदाज्ञया आजग्मुरथ देशेभ्यः सर्वेभ्यो ब्रह्मवादिनः। ते च शिष्याः समागम्य मुनिम् ज्वलिततेजसम् ऊचुश्च वचनम् सर्वम् सर्वेषाम् ब्रह्मवादिनाम्। श्रुत्वा ते वचनम् सर्वे समायान्ति द्विजातयः सर्वदेशेषु चागच्छन् वर्जयित्वा महोदयम्। वासिष्ठम् यच्छतम् सर्वम् क्रोधपर्याकुलाक्षरम् यथाह वचनम् सर्वम् शृणुत्वम् मुनिपुङ्गवा। क्षत्रियो याजको यस्य चण्डालस्य विशेषतः कथम् सदसि भोक्तारो हविस्तस्य सुरर्षयः। ब्राह्मणा वा महात्मानो भुक्त्वा चाण्डालभोजनम् कथम् स्वर्गम् गमिष्यन्ति विश्वामित्रेण पालिताः। एतद्वचननैष्ठुर्यमूचुः संरक्तलोचनाः वासिष्ठा मुनिशार्दूल सर्वे सह महोदयाः। तेषाम् तद्वचनम् श्रुत्वा सर्वेषाम् मुनिपुङ्गवः क्रोधसंरक्तनयनः सरोषमिदमब्रवीत् यद्दूषयन्त्यदुष्टम् माम् तप उग्रम् समास्थितम्। भस्मीभूता दुरात्मानो भविष्यन्ति न संशयः अद्य ते कालपाशेन नीता वैवस्वतक्षयम्। सप्तजातिशतान्येव मृतपाः सम्भवन्तु ते श्वमांसनियताहारा मुष्टिका नाम निर्घृणाः। विकृताश्च विरूपाश्च लोकाननुचरन्त्विमान् महोदयश्च दुर्बुद्धिर्मामदूष्यम् ह्यदूषयत्। दूषितः सर्वलोकेषु निषादत्वम् गमिष्यति प्राणातिपातनिरतो निरनुक्रोशताम् गतः। दीर्घकालम् मम क्रोधात् दुर्गतिम् वर्तयिष्यति। एतावदुक्त्वा वचनम् विश्वामित्रो महातपाः विरराम महातेजा ऋषिमध्ये महामुनिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 59तमः सर्गः।